संक्रमणम् संस्कृत संक्रमणम् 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 संस्कृत संक्रमणम् वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री शार्वरी फाल्गुण बहुल दशम्याः बुधवासरस्य तदनु एकविंशत्युत्तर द्विसहस्रतम वर्षस्य एप्रिल सप्तम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृत भारती तेलंगाणा। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचिका शैलजा निट्टला। वार्ता संपादकः श्री सामल मोहनवर्यः। अद्यतन वार्ताः। अनंताकाशात् पादकंदुक क्रीडांगण परिमाणं ग्रहशकलमेकं एक सेकेंड काले 9 किलोमीटर्स वेगेन आगामी मे मासे भूमिं लगितुं अवकाशः अस्ति इति अमेरिकायाः अंतरिक्ष परिशोधना संस्था नासा ह्यः सूचितवती। भारत प्रधानी श्रीमान् नरेंद्र मोदी महोदयः अद्य सायं 7 वादने वार्षिक परीक्षासु भागग्रहीतृभिः छात्रैः सह छात्राणां मातापितृभिः सह अध्यापकैः सह च अन्तर्जालमाध्यमेन विनूतनतया चर्चा कार्यक्रमं संचालयिष्यति इति। भारते करोनया प्रपीडितानां संख्या दिनदिनं अभिवर्ध्य गत 24 घंटासु 1 लक्षाधिका संजाता। करोना निवारक सूचिका प्रदानमपि अतिवेगेन प्रचलति। सर्वे जनाः अवश्यं करोना नियमान् अनुपालयेयुः। तथैव सर्वे सर्वकारीय उद्योगिनः अवश्यं निवारक सूचिकां स्वीकुर्युः इति च केंद्र सर्वकारः ह्यः सूचितवान्। गुजरात राज्यस्य सूरत स्वर्णकाराः करोना निवारक सूचिका स्वीकर्तृभ्यः महिलाभ्यः नासिकाभरणं पुरुषेभ्यः हस्ताभरणं च दद्मः इत्येवं निवारक सूचिका स्वीकरणार्थं प्रजाः प्रोत्साहयन्ति। आंध्रप्रदेशे विद्यमानाः हस्तकलाकाराः मेम्पा सहकारेण ई-कॉमर्स माध्यमेन च अन्तर्जाले एव स्वीयोत्पत्तीनां विक्रयणं कृत्वा लाभान्विताः भवन्ति। तेलंगाणायाः करीनगर जनपदस्य खासिमपेट ग्रामस्य निवासी कृषिभारतं संस्थायाः व्यवस्थापकः कौटिल्यकृष्णन् नाम युवक कृषकः वेदकृषिं कृत्वा अर्थात् कृषिक्षेत्रे क्षीरं मधु अग्निहोत्रभस्मं च संस्थाप्य केवलं गोमयं एव करीशरूपेण उपयुज्य 100% कृष्णव्रीहिधान्यं प्राप्तवान्। तदनन्तरं भाषमाणः कौटिल्यकृष्णन् महोदयः देशीयबीजानाम् उपयोगेन कीटकाः अधिकाः न भवन्ति, अधिकजलस्य आवश्यकता अपि न भवति, सर्वभूमिषु अपि उत्पादनं शक्यम् इत्येवं ह्यः संसूचितवान् इति वार्ताः। अद्यतनं सुभाषितं। प्रत्यक्षे गुरवस्तुत्याः परोक्षे मित्रबान्धवाः कर्मान्ते दासभृत्याश्च न कदाचन पुत्रकाः। भावः गुरूणां स्तुतिं प्रत्यक्षे एव कर्तुं शक्नुवन्ति, मित्रबान्धवानां स्तुतिं परोक्षे एव कुर्यात्, दासानां भृत्यानां च स्तुतिं विधिनिर्वहणसमनन्तरमेव कुर्यात्, किन्तु स्वपुत्राणां स्तुतिं कदापि न कुर्यात् इति। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतेन पाठनं संस्कृताय जीवनम्।